यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमम् तस्मिंस्तु दिवसे शूरो युधाजित् समुपेयिवान् पुत्रकेकेयराजस्य साक्षात् भरतमातुलः दृष्ट्वा पृष्ट्वा च कुशलम् राजानामिदम् अब्रवीत् केकेयाधिपति राजा स्नेहात् कुशलमब्रवीत् येषां कुशलकामोऽसि तेषां सम्प्रत्यनामयम् स्वश्रियं मम राजेन्द्र द्रष्टुकामो महीपतिः तदर्थमुपयातोऽहम् अयोध्यां रघुनन्दन श्रुत्वा त्वहमयोध्यायां विवाहार्थं तवात्मजान् मिथिलामुपयातांस्तु त्वया सह महीपते त्वरयाभ्युपयातोऽहम् द्रष्टुकामस्वसुसुतम् अथ राजा दशरथः प्रियातिथिम् उपस्थितम् दृष्ट्वा परमसत्कारे पूजार्हं समपूजयत् ततस्तामुषितो रात्रिं सह पुत्रैर्महात्मभिः प्रभाते पुनरुत्थाय कृत्वा कर्माणि कर्मवित् ऋषिंस्तदा पुरस्कृत्य यज्ञवाटमुपागमत् युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः भ्रातृभिः सहितो रामः कृतकौतुकमङ्गलः वसिष्ठं पुरतः कृत्वा महर्षीणम् अपरानपि पितुः समीपमाश्रित्य तस्थौ भ्रातृभिरावृतः वसिष्ठो भगवानीत्य वैदेहमिदम् अब्रवीत् राजा दशरथो राजन् कृतकौतुकमङ्गलैः पुत्रैर्नरवरश्रेष्ठ दातारमभिकाङ्क्षति दातृप्रतिग्रहीतृभ्यां सर्वार्था प्रभवन्ति स्वधर्मं प्रतिपद्यस्व कृत्वा वैवाह्यमुत्तमम् इत्युक्तपरमोदारो वसिष्ठेन महात्मना प्रत्युवाच महातेजा वाक्यं परमधर्मवित् कस्थितप्रतिहारो मे कस्याज्ञा सम्प्रतीक्ष्यते स्वगृहे को विचारोऽस्ति यथा राज्यमिदं तव कृतकौतुक सर्वस्वा वेदिमूलमुपागताः मम कन्या मुनिश्रेष्ठ दीप्ता वह्नेरिवार्चिषः सज्जोऽहं त्वत्प्रतीक्ष्मोऽस्मि वेद्यामस्यां प्रतिशितः अविघ्नं कुरुतां राजा किमर्थमवलम्बते तद्वाक्यं जनकेनोक्तं श्रुत्वा दशरथस्तदा प्रवेशयामास सुतान् सर्वान् ऋषिगणानपि ततो राजा विदेहानां वसिष्ठमिदमब्रवीत् कारयस्व ऋषि सर्वमृषिभिः सह धार्मिक रामस्य लोकरामस्य क्रियां वैवाहिकीं प्रभो तथेत्युक्त्वा तु जनकं वसिष्ठो भगवान् ऋषिः विश्वामित्रं पुरस्कृत्य शतानन्दं च धार्मिकम् प्रपामध्ये तु विधिवत् वेदीं कृत्वा महातपाः अलञ्चकारतां वेदीं गन्धपुष्पैः समन्ततः सुवर्णपालिकाभिश्च
छिद्रकुम्भैश्च साङ्कुरैः अङ्कुराढ्यैः शरावैश्च धूपपात्रैः सधूपकैः शङ्खपात्रैः सस्रुवैः सस्रुग्भिः पात्रैरघ्यार्भिपूरितैः लाजपूर्णैश्च पात्रेभिरक्षतैरभिसंस्कृतैः दम्भैर्समैः समास्तीर्य विधिवन्मन्त्रपूर्वकम् अग्निमादाय वेद्यां तु विधिमन्त्रपुरस्कृतम् जुहावाग्नौ महातेजा वसिष्ठो भगवान् ऋषिः ततः सीतां समानीय सर्वाभरणभूषिताम् समक्षमग्नि संस्थाप्य राघवाभिमुखे तदा अब्रवीज्जनको राजा कौसल्यानन्दवर्धनम् इयं सीता मम सुता सहधर्मचरी तव प्रदीच्छ चैनां भद्रं ते पाणिं गृह्णीष्व पाणिना पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा प्राक्षिपद्राजा मन्त्रपूतं जलं तदा साधु साध्विति देवानां ऋषीणां वदतां तदा देवदुन्दुभिर्निर्घोषः पुष्पवर्षो महानभूत् एवं दत्त्वा तदा सीतां मन्त्रोदकपुरस्कृताम् अब्रवीज्जनको राजा हर्षेणाभिपरिप्लुतः लक्ष्मणा गच्छ भद्रं ते ऊर्मिळामुद्यतां मया प्रतीच्छ पाणिं गृह्णीष्व मा भूत्कालस्य पर्ययः तमेव मुक्त्वा जनको भरतं चाभ्यभाषत गृहाण पाणिं माण्डव्या पाणिना रघुनन्दन शत्रुघ्नं चापि धर्मात्मा अब्रवीज्जनकेश्वरः श्रुतकीर्त्या महाबाहो पाणिं गृह्णीष्व पाणिना सर्वे भवन्तः सौम्याश्च सर्वे सुचरितव्रताः पत्नीभिः सन्तु काकुत्स्था मा भूत्कालस्य पर्ययः जनकस्य वचः श्रुत्वा पाणिं पाणिभिरास्पृशन् चत्वारस्ते चतस्रिणां वसिष्ठस्य मते स्थिताः अग्निं प्रदक्षिणीकृत्य वेदिं राजानमेव च ऋषिंश्चैव महात्मानः स भार्या रघुसत्तमा यथोक्तेन तथा चक्रुर्विवाहं विधिपूर्वकम् काकुत्स्थैश्च गृहीतेषु ललितेषु च पाणिषु पुष्पवृष्टिर्महत्यासि दन्तरिक्षात् सुभास्वरा दिव्यदुन्दुभिर्निर्घोषैर्गीतवादित्रनिस्वनैः न नृतुश्चाप्सरसङ्घा गन्धर्वाश्च जगःकलं विवाहे रघुमुख्यानां तदद्भुतमदृश्यत ईदृशो वर्तमाने तु तूर्यो धुष्टनिनादिते त्रिरग्निं ते परिक्रम्य ऊहुर्भार्यां महौजसः अथोपकार्यां जग्मुस्ते स भार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् सर्षिसङ्घः स बान्धवः
यस्मिंस्तु दिवसे राजा चक्रे गोदानमुत्तमम् तस्मिंस्तु दिवसे शूरो युधाजित् समुपेयिवान् पुत्रकेकेयराजस्य साक्षात् भरतमातुलः दृष्ट्वा पृष्ट्वा च कुशलं राजानामिदम् अब्रवीत् केकेयाधिपति राजा स्नेहात् कुशलमब्रवीत् एषा कुशलकामोऽसि तेषां सम्प्रत्यनामयम् स्वश्रियं मम राजेन्द्र द्रष्टुकामो महीपतिः तदर्थमुपयातोऽहम् अयोध्यां रघुनन्दन श्रुत्वा त्वहमयोध्यायां विवाहार्थं तवात्मजान् मिथिलामुपयातांस्तु त्वया सह महीपते त्वरयाभ्युपयातोऽहम् द्रष्टुकामस्वसुसुतम् अथ राजा दशरथः प्रियातिथिम् उपस्थितम् दृष्ट्वा परमसत्कारे पूजार्हं समपूजयत् ततस्तामुषितो रात्रिं सह पुत्रैर्महात्मभिः प्रभाते पुनरुत्थाय कृत्वा कर्माणि कर्मवित् ऋषिंस्तदा पुरस्कृत्य यज्ञवाटमुपागमत् युक्ते मुहूर्ते विजये सर्वाभरणभूषितैः भ्रातृभिः सहितो रामः कृतकौतुकमङ्गलः वसिष्ठं पुरतः कृत्वा महर्षीणम् अपरानपि पितुः समीपमाश्रित्य तस्थौ भ्रातृभिरावृतः वसिष्ठो भगवानीत्य वैदेहमिदम् अब्रवीत् राजा दशरथो राजन् कृतकौतुकमङ्गलैः पुत्रैर्नरवरश्रेष्ठ दातारमभिकाङ्क्षति दातृप्रतिग्रहीतृभ्यां सर्वार्था प्रभवन्ति स्वधर्मं प्रतिपद्यस्व कृत्वा वैवाह्यमुत्तमम् इत्युक्तपरमोदारो वसिष्ठेन महात्मना प्रत्युवाच महातेजा वाक्यं परमधर्मवित् कस्थितप्रतिहारो मे कस्याज्ञा सम्प्रतीक्ष्यते स्वगृहे को विचारोऽस्ति यथा राज्यमिदं तव कृतकौतुक सर्वस्वा वेदिमूलमुपागताः मम कन्या मुनिश्रेष्ठ दीप्ता वह्नेरिवार्चिषः सज्जोऽहं त्वत्प्रतीक्ष्मोऽस्मि वेद्यामस्यां प्रतिशितः अविघ्नं कुरुतां राजा किमर्थमवलम्बते तद्वाक्यं जनकेनोक्तं श्रुत्वा दशरथस्तदा प्रवेशयामास सुतान् सर्वान् ऋषिगणानपि ततो राजा विदेहानां वसिष्ठमिदमब्रवीत् कारयस्व ऋषि सर्वमृषिभिः सह धार्मिक रामस्य लोकरामस्य क्रियां वैवाहिकीं प्रभो तथेत्युक्त्वा तु जनकं वसिष्ठो भगवान् ऋषिः विश्वामित्रं पुरस्कृत्य शतानन्दं च धार्मिकं प्रपामध्ये तु विधिवत् वेदीं कृत्वा महातपाः अलञ्चकारतां वेदीं गन्धपुष्पैः समन्ततः सुवर्णपालिकाभिश्च छिद्रकुम्भैश्च साङ्कुरैः अङ्कुराढ्यैः शरावैश्च
धूपपात्रैः सधूपकैः शङ्खपात्रैः सस्रुवैः सस्रुग्भिः पात्रैरघ्यार्भिपूरितैः लाजपूर्णैश्च पात्रेभिरक्षतैरभिसंस्कृतैः दम्भैर्समैः समास्तीर्य विधिवन्मन्त्रपूर्वकम् अग्निमादाय वेद्यां तु विधिमन्त्रपुरस्कृतम् जुहावाग्नौ महातेजा वसिष्ठो भगवान् ऋषिः ततः सीतां समानीय सर्वाभरणभूषिताम् समक्षमग्नि संस्थाप्य राघवाभिमुखे तदा अब्रवीज्जनको राजा कौसल्यानन्दवर्धनम् इयं सीता मम सुता सहधर्मचरी तव प्रदीच्छ चैनां भद्रं ते पाणिं गृह्णीष्व पाणिना पतिव्रता महाभागा छायेवानुगता सदा इत्युक्त्वा प्राक्षिपद्राजा मन्त्रपूतं जलं तदा साधु साध्विति देवानां ऋषीणां वदतां तदा देवदुन्दुभिर्निर्घोषः पुष्पवर्षो महानभूत् एवं दत्त्वा तदा सीतां मन्त्रोदकपुरस्कृताम् अब्रवीज्जनको राजा हर्षेणाभिपरिप्लुतः लक्ष्मणा गच्छ भद्रं ते ऊर्मिळामुद्यतां मया प्रतीच्छ पाणिं गृह्णीष्व मा भूत्कालस्य पर्ययः तमेव मुक्त्वा जनको भरतं चाभ्यभाषत गृहाण पाणिं माण्डव्या पाणिना रघुनन्दन शत्रुघ्नं चापि धर्मात्मा अब्रवीज्जनकेश्वरः श्रुतकीर्त्या महाबाहो पाणिं गृह्णीष्व पाणिना सर्वे भवन्तः सौम्याश्च सर्वे सुचरितव्रताः पत्नीभिः सन्तु काकुत्स्था मा भूत्कालस्य पर्ययः जनकस्य वचः श्रुत्वा पाणिं पाणिभिरास्पृशन् चत्वारस्ते चतस्रिणां वसिष्ठस्य मते स्थिताः अग्निं प्रदक्षिणीकृत्य वेदिं राजानमेव च ऋषिंश्चैव महात्मानः सभार्या रघुसत्तमा यथोक्तेन तथा चक्रुर्विवाहं विधिपूर्वकम् काकुत्स्थैश्च गृहीतेषु ललितेषु च पाणिषु पुष्पवृष्टिर्महत्यासि दन्तरिक्षात् सुभास्वरा दिव्यदुन्दुभिर्निर्घोषैर्गीतवादित्रनिस्वनैः न नृतुश्चाप्सरसङ्घा गन्धर्वाश्च जगःकलं विवाहे रघुमुख्यानां तदद्भुतमदृश्यत ईदृशो वर्तमाने तु तूर्यो धुष्टनिनादिते त्रिरग्निं ते परिक्रम्य ऊहुर्भार्यां महौजसः अथोपकार्यां जग्मुस्ते सभार्या रघुनन्दनाः राजाप्यनुययौ पश्यन् सर्षिसङ्घः स बान्धवः